कस्मिन्नंगे तपो अस्यादिष्टति कस्मिन्नंगे ऋतमस्याख्याहीतम् परव्रतम् श्रद्धास्य तिष्ठति कस्मिन्नंगे सत्यमस्य प्रतिष्ठितम् कस्मादङ्गाद्यीप्यते अग्निरस्य कस्मान्नवते मातरिश्वाः कस्मादङ्गाद्विमीमेते चन्द्रमाः महस्कम्भस्य विमानोऽङ्गम् कस्मिन्नङ्गे तिष्ठति भूमिरस्य कस्मिन्नङ्गे तिष्ठत्यन्तरिक्षम् कस्मिन्नङ्गे तिष्ठत्याहीताद्योः कस्मिन्नङ्गे तिष्ठत्युत्तरम् दिवः प्रेप्सम् दीप्यत ऊर्ध्वो अग्निह्वा प्रेप्सम् भवते मातरिश्वाः यत्र प्रेप्सम् तीरभिजम् चावृतस्कम्भन्तम् ब्रूहिगतमस्मि देवतः क्वार्धमादाः परम् निवादाः संवत्सरेण सहतम् विदानाः यत्र यन्द्रतमो यत्रातरा स्कम्भन्तम् ब्रूहिगतमस्मि देवतः प्रेत्सन्तीरूपे अहोरात्रद्रवनः संविधाने यत्र प्रेत्सन्तीरभिजन्द्रावस्तम्भन्तम् ब्रूहि गतमस्मि देवतः यस्मिन् स्तब्धा प्रजापतिर्लोकान् सर्वान् अधारयत् स्तम्भन्तम् ब्रूहि गतमस्मि देवतः यत्परमावयच्च मध्यमम् प्रजापतिस्तदे विश्वरूपम् क्रियतास्तम्भप्रवीवेशभूतम् कियद्भविष्यतम् वासरे स्यात् एकम् यदङ्गमग्रेणोत्सहस्रधा क्रियतास्तम्भप्रवीवेश तत्र यत्र लोकांश्चैकोशांश्चापो ब्रह्मजनाः विदुः असच्च यत्र सच्चान्तस्कम्भन्तम् ब्रूहिरदेवस्वे देवतः यत्र तपः पराक्रम्य व्रतम् धारयत्युत्तरम् व्रतम् च यत्र श्रद्धापो ब्रह्म समाहीतास्कम्भन्तम् ब्रूहिरदेवस्वे देवतः यस्मिन् भूमिरन्तरिक्षम् द्योर्यस्मिन्नध्याहीता यत्राग्निश्चन्द्रमा सूर्यो वातम् तिष्ठम् चात्मीतास्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य त्रयस्त्रिंशद्देवा अङ्गे सर्वे समाहिताः सम्भन्तम् ब्रूहिगतमस्मि देवतः यत्र गणयः प्रथमाचार्यः सामयजुर्महे एकर्षर्यस्मिन्नार्पितस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यत्रावृतम् च मृत्युश्च पुरुषेधि समाहिते समुद्रो यस्य नाड्या पुरुषेधि समाहितास्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य ततस्रः प्रतिशो नाड्या तिष्ठन्ति प्रव्यसाः यज्ञो यत्र पराक्रान्तस्कम्भन्तम् ब्रूहिगतमस्मि देवतः ये पुरुषे ब्रह्म विदुस्ते वेदुः परमेष्ठिनम् यो वेद परमेष्ठिनम् यश्च वेद प्रजापतिम् ज्येष्ठये ब्राह्मणम् विदुस्ते स्तम्भमनुसंवेदुः यस्य शिरो वैश्वानश्चक्षुरङ्गीरसो भवन् अङ्गारिजस्य जातमस्कम्भन्तम् ब्रूहिगतमस्ति देवतः यस्य ब्रह्मयुभयमाहुर्यमधुकषामुता विराजमोभुभवयस्याहुस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्मादृजो अपादक्षम् यजुर्यस्मादपाकषम् सामाहारियस्य लोमाहन्यथर्वाङ्गिरसोमुखम् स्तम्भन्तम् ब्रूहिगतमस्ति देवतः अदर्शाकाम् प्रतिष्ठन्तीम् परमणि भजनाः विदुः उतो सम्मन्यते शाखाः उपासते यत्रादित्याश्च रुद्राश्च वसवश्च समाहिताः भूतम् च यत्र भव्यम् च सर्वे लोकाः प्रतिष्ठितास्तम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य त्रयस्त्रिंशद्देवा निधिम् गच्छन्ति सर्वदा निधिन्द्रमज्ञको वेदयम् देवाभिरक्षथ यत्र देवा ब्रह्मविदो ब्रह्मज्येष्ठमुपासते
योवेतान् विद्यात् प्रत्यक्षम् स ब्रह्मा वेदीता स्यात् बृहन्तो नाम ते देवाले स तः परिजज्ञिरे एकम् तदङ्गम् स्कम्भस्याशयदापावजनाः यत्र स्कम्भप्रजलयम् पुराणम् व्यवर्तयत् एकम् तदङ्गम् स्कम्भस्य पुराणमनुसंवेदुः यस्य त्रयस्त्रिंशत् देवाङ्गे गात्राभिभेदिरे तान् वै त्रयस्त्रिंशत् देवालेके ब्रह्मविदो विदुः हिरण्यगर्भम् परममानत्युज्जञ्जना विदुः स्कम्भस्तदग्रे प्रासिञ्चद्धिरण्यल्लोके अन्तरा स्कम्भे लोका स्कम्भे तपःस्कम्भे धृतमाहीतम् स्कम्भत्वा वेद प्रत्यक्षमिन्द्रे सर्वम् समाहीतम् इन्द्रे लोकायिन्द्रे तप इन्द्रे धृतमाहीतम् इन्द्रम् त्वा वेद प्रत्यक्षम् स्कम्भे सर्वम् प्रतिष्ठितम् नामनाम् नाजोहनेति पुरादोर्याः पुरोषदाः यदः प्रथमम् सम्बभूवराज्यविजायस्मान्नान्यत्परमस्ति भूतम् यस्य भूमिप्रमान्तरिक्षमुतोदरम् दिवम् यश्चक्रे मुहूर्धानम् तस्मै ज्येष्ठाय ब्रह्माणे नमः यस्य सूर्यश्चक्षश्चन्द्रमाश्च पुनः नमः अग्नेयश्चक्रास्याम् तस्मै ज्येष्ठाय ब्रह्माणे नमः यस्य प्राणावानो चक्षुरङ्गेरसोभवन् दिशो यश्चक्रे प्रज्ञानेस्तस्मै ज्येष्ठाय ब्रह्माणे नमः स्कम्भोदाधारद्या वा पृथिवी वेदिने स्कम्भोदाधारोर्वान्तरिक्षम् स्कम्भोदाधारप्रदिशर्वे स्कम्भजिदम् विश्वम्भवनमावीवेश यश्रमात्मपरसो जातो लोकान् सर्वान् समानशे सोमय्यश्चक्रे केवलम् तस्मै ज्येष्ठाय ब्रह्माणे नमः कथम् मातो नेलयति कथम् नरमते मनः किमाप सत्यम् प्रेप्सम् ते नेलयन्ति कदाचन महद्यक्षम् भुवनस्य मध्ये तपाधिक्रान्तम् सलिलस्य पृष्ठे तस्मिन् क्षयन्ते युगे च देवावृक्षस्य स्कन्धः परितरिवसाः यस्मै हस्ताभ्याम् पादाभ्याम् वाचा श्रोत्रे चक्षुषा यस्मै देवाः सदा वयम् प्रयच्छन्ति विदेवेकम् स्तम्भम् ब्रूहितमस्मि देवतः अपरतस्य हतन्तमो व्यावृत्तस्त पाप्मनाः सर्वाणि तस्मिन् ज्योतिम् श्रियाधित्रीणि प्रजापतौ यो वेदसं हिरण्यम् तिष्ठन्तम् सलिले वेद स वैरुह्य प्रजापतिः तन्त्रमेकेः युवजीविरूपे अभ्याक्रामम् वयतश्चन्नयूषम् कान्यातन्तो स्थिरतेः धत्ते अन्यानापवृञ्जाते न मातो अन्तम् तयोः रहम् परहृत्यन्तोरिभदविजानामि यतरा परस्तात् पुमाहानेन द्वयत्युग्रेण त्रिपुमाहानेन द्विजभाराधिनाके इमे मयोगः उपतस्तमरुणिवम् सामानि चक्रस्तसराणि पादरवे